विशालाय भीमाय च नमो नमः। मधुपर्कं प्रदास्यामि गृहाण तमुमापते। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर देवताभ्यो नमः इति मधुपर्कं समर्पयामि। अथ पञ्चामृतस्नानम्। आप्यायस्व समेत विश्वतस्वमवृष्णीं भवावाजस सङ्गते इति क्षीरेण स्नपयामि। क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। आपोहिष्ठामयो भवस्तानुमूर्जे तथा तनामहे रणाय चक्षुषे यो विश्वतमो रसस्तस्य भजेते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मधा आपोजनयथा च नः। दधिक्रावण्णो गारिषं जिष्णोरस्वस्य वाजिनः सुरभिणोमुखाकर्तृण आयुगुंशीतार्षत् इति दध्ना स्नपयामि। नदीस्नानानन्तरं शुद्धोदकस्नानम्। आपोहिष्ठामयो भूस्थानमूर्त्ये तथा तना महेरणाय चक्षुषे यो विश्वतमो रसस्तस्य भाजयते हनः वसतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मधा आपोजन यथा च नः। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सवितोत्पना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। आज्यस्नानानन्तरं शुद्धोदकस्नानं। आपोहिष्ठामयो भोस्थानमूर्जे तथा तनामहेरणाय चक्षुषे यो विश्वतमो रसस्तस्य भाजयते हनः वसतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आपोजन यथा च नः। ॐ मधुवातारदाय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधि मधुनक्तमतोषसि मधुमत्पाद्यमृजा मधुदोषि समापिता मधुमानो वनस्पतिर्मधुमागुमस्तु सूर्यः मा दीर्घावो भवन्तु नः इति मधुना स्नपयामि। मधुस्नानानन्तरं शुद्धोदकस्नानम्। आपोहिष्ठामयो भूस्थानमूर्जे तथा तनामहेरणाय चक्षुषे यो विश्वतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मदा आभोजनीयथा च नः। स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय सहुवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पते मधुकामधाभ्य इति शर्करेण स्नपयामि। शर्करस्नानानन्तरं शुद्धोदकस्नानम्। आपोहिष्ठामयो भूस्थानमूर्जे तथा तनामहेरणाय चक्षुषे यो विश्वतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मधा आपोजन यथा च नः। अथ मोदकेन स्नपयामि। यः फलनीर्या फलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तामञ्जन्मोऽसः इति फलोदकेन स्नपयामि। नम ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमोग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः सश्व्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवे नातिभवे भवस्वां भगवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तकोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः इति शुद्धोदकस्नानं समर्पयामि। स्नानान्ते शुद्ध आचमनीयं समर्पयामि। మనస్సు సంకల్పమస్తు. వైదిక శ్రీ విద్యాపీఠ స్థిత శ్రీ మహామాయ శివాచండికా పంచాయతీ దేవతా సహిత. కార్తీక మాసోత్సవాంగత్వేన ఆవాహిత సర్వాభ్యో దేవతాభ్యో సహిత గణపతి సుబ్రహ్మణ్య ధర్మశాస్త్ర సహిత శ్రీ విశాలాక్షి అన్నపూర్ణా సమేత కాశీ విశ్వేశ్వర స్వామి దేవతాభ్యో నమః. కర్పూరానంద నీరాజనం దర్శయామి. ఆనంద నీరాజనానందం శుద్ధ ఆచమనీయం సమర్పయామి. నమస్కరోమి నమః పార్వతీపతయే. హర హర మహాదేవ హర శంభో శంకర శ్రీమద్రమారమణ గోవిందో హరి. ఓం రాజాధిరాజాయ ప్రసహ్య.